ओम श्री गणेशाय नमः। व्यंकटेशो वासुदेवः प्रद्युम्नो अमित विक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो व्यंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोलपुत्र प्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युत अनंत गोविंदो विष्णोर्वेंकटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेव शिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठे घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्यं राजसन्मानं भुक्ति मुक्ति फलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामी पुष्करिणी तीरे रमया सह मोदते कल्याणात् भूतगात्राय कामितार्थप्रदायिने श्रीमद वेंकटनाथाय श्रीनिवासाय ते नमः। वेंकटाद्रि समं स्थानं ब्रह्माण्डे नास्ति किंचन वेंकटेश समं देवो न भूतो न भविष्यति अवधूत चिंतन श्री गुरुदेव दत्त। ओम श्री गणेशाय नमः। व्यंकटेशो वासुदेवः प्रद्युम्नो अमित विक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो व्यंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोलपुत्र प्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युत अनंत गोविंदो विष्णोर्वेंकटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेव शिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठे घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्यं राजसन्मानं भुक्ति मुक्ति फलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामी पुष्करिणी तीरे रमया सह मोदते कल्याणात् भूतगात्राय कामितार्थप्रदायिने श्रीमद वेंकटनाथाय श्रीनिवासाय ते नमः। वेंकटाद्रि समं स्थानं ब्रह्माण्डे नास्ति किंचन वेंकटेश समं देवो न भूतो न भविष्यति अवधूत चिंतन श्री गुरुदेव दत्त। ओम श्री गणेशाय नमः। व्यंकटेशो वासुदेवः प्रद्युम्नो अमित विक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो व्यंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोलपुत्र प्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां
भयकृत् भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युत अनंत गोविंदो विष्णोर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेव शिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठे घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यतिष्ठतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्यं राजसन्मानं भुक्ति फलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामी पुष्करिणी तीरे रमया सह मोदते कल्याणात् भूतगात्राय कामितार्थप्रदायिने श्रीमद वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाद्रि समं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेश समं देवो न भूतो न भविष्यति अवधूत चिन्तन श्री गुरुदेव दत्त। ओम श्री गणेशाय नमः। व्यङ्कटेशो वासुदेवः प्रद्युम्नो अमितविक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधराः पुरुषोत्तमः चोलपुत्र प्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृत् भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युत अनंत गोविंदो विष्णोर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेव शिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यतिष्ठतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्यं राजसन्मानं भुक्ति फलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामी पुष्करिणी तीरे रमया सह मोदते कल्याणात् भूतगात्राय कामितार्थप्रदायिने श्रीमद वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाद्रि समं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेश समं देवो न भूतो न भविष्यति अवधूत चिन्तन श्री गुरुदेव दत्त। ओम श्री गणेशाय नमः। व्यङ्कटेशो वासुदेवः प्रद्युम्नो अमितविक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधराः पुरुषोत्तमः चोलपुत्र प्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृत् भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युत अनंत गोविंदो विष्णोर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेव शिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात्
बद्धो मुच्येत बंधनात् यद्यतिष्ठतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्यं राजसन्मानं भुक्ति मुक्ति फलप्रदम् विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामी पुष्करिणी तीरे रमया सह मोदते कल्याणात् भूतगात्राय कामितार्थप्रदायिने श्रीमत वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाद्रि समं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेश समं देवो न भूतो न भविष्यति अवधूत चिंतन श्री गुरुदेव दत्त। ओम श्री गणेशाय नमः। व्यंकटेशो वासुदेवः प्रद्युम्नो अमित विक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो व्यंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधराः पुरुषोत्तमः चोलपुत्र प्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युत अनंत गोविंदो विष्णोर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेव शिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमित तेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठे घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यतिष्ठतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्यं राजसन्मानं भुक्ति मुक्ति फलप्रदम् विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामी पुष्करिणी तीरे रमया सह मोदते कल्याणात् भूतगात्राय कामितार्थप्रदायिने श्रीमत वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाद्रि समं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेश समं देवो न भूतो न भविष्यति अवधूत चिंतन श्री गुरुदेव दत्त। ओम श्री गणेशाय नमः। व्यंकटेशो वासुदेवः प्रद्युम्नो अमित विक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो व्यंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधराः पुरुषोत्तमः चोलपुत्र प्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युत अनंत गोविंदो विष्णोर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेव शिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमित तेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठे घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यतिष्ठतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्यं राजसन्मानं भुक्ति मुक्ति फलप्रदम् विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामी पुष्करिणी तीरे रमया सह मोदते कल्याणात् भूतगात्राय कामितार्थप्रदायिने श्रीमत वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाद्रि समं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेश समं देवो न भूतो न भविष्यति
अवधूत चिंतन श्री गुरुदेव दत्त. ओम श्री गणेशाय नमः. व्यंकटेशो वासुदेवः प्रद्युम्नो अमित विक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो व्यंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोलपुत्र प्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युत अनंत गोविंदो विष्णोर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेव शिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठे घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्यं राजसन्मानं भुक्ति फलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामी पुष्करिणी तीरे रमया सह मोदते कल्याणात् भूतगात्राय कामितार्थप्रदायिने श्रीमद वेङ्कटनाथाय श्रीनिवासाय ते नमः. वेङ्कटाद्रि समं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेश समं देवो न भूतो न भविष्यति. अवधूत चिंतन श्री गुरुदेव दत्त. ओम श्री गणेशाय नमः. व्यंकटेशो वासुदेवः प्रद्युम्नो अमित विक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो व्यंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोलपुत्र प्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युत अनंत गोविंदो विष्णोर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेव शिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठे घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्यं राजसन्मानं भुक्ति फलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामी पुष्करिणी तीरे रमया सह मोदते कल्याणात् भूतगात्राय कामितार्थप्रदायिने श्रीमद वेङ्कटनाथाय श्रीनिवासाय ते नमः. वेङ्कटाद्रि समं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेश समं देवो न भूतो न भविष्यति. अवधूत चिंतन श्री गुरुदेव दत्त. ओम श्री गणेशाय नमः. व्यंकटेशो वासुदेवः प्रद्युम्नो अमित विक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो व्यंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोलपुत्र प्रियशान्तो
ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृत्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युत अनंत गोविंदो विष्णोर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यतिष्ठतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामी पुष्करिणी तीरे रमया सह मोदते कल्याणात् भूतगात्राय कामितार्थप्रदायिने श्रीमत वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाद्रि समं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेश समं देवो न भूतो न भविष्यति अवधूत चिन्तन श्री गुरुदेव दत्त। ओम श्री गणेशाय नमः। व्यङ्कटेशो वासुदेवः प्रद्युम्नो अमितविक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधराः पुरुषोत्तमः चोलपुत्र प्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृत्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युत अनंत गोविंदो विष्णोर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यतिष्ठतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामी पुष्करिणी तीरे रमया सह मोदते कल्याणात् भूतगात्राय कामितार्थप्रदायिने श्रीमत वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाद्रि समं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेश समं देवो न भूतो न भविष्यति अवधूत चिन्तन श्री गुरुदेव दत्त। ओम श्री गणेशाय नमः। व्यङ्कटेशो वासुदेवः प्रद्युम्नो अमितविक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वरा